ॐ शैलपुत्री ध्यानम् वन्दे वाञ्छितलाभाय चन्द्रार्तकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं पूर्णेन्दुनिभागौरीं मूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पट्टाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिताम् प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यस्नेहमुखीं क्षीणमध्यां नितम्बिनीं। शैलपुत्री स्तोत्रम्। प्रथमदुर्गात्वं हि भवसागरतारिणी धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी भुक्तिमुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। शैलपुत्री प्रणमाम्यहम्।